द्वितीयः सर्गः निशागमप्रतीक्षा ससागरमनाधृष्ट्यम् अतिक्रम्य महाबलः त्रिकूटशिखरे लङ्काम् स्थिताम् स्वस्थो ददर्शः ततः पादपमुक्तेन पुष्पवर्षेण वीर्यवान् अभिवृष्टस्थितस्तत्र बभौ पुष्पमयो यथा योजनानाम् शतम् श्रीमांस्तीर्त्वाप्युत्तमविक्रमः अनिश्वसन् कपिस्तत्र नग्लानिमधिगच्छति शतान्यहम् योजनानाम् क्रमेयम् सुबहून्यपि किम् पुनः सागरस्यान्तम् सङ्ख्यातम् शतयोजनम् स तु वीर्यवताम् श्रेष्ठः प्लवतामपि चोत्तमः जगाम वेगवाम् लङ्काम् लङ्घयित्वा महोदधिम् शाद्वलानि च नीलानि गन्धवन्ति वनानि च गण्डवन्ति च मध्येन जगाम नगवन्ति च शैलांश्च तरुभिश्छन्नान् वनराजीश्च पुष्पिताः अभिचक्राम तेजस्वी हनूमान् प्लवगर्षभः स तस्मिन्नचले तिष्ठन् वनान्युपवनानि च स नगाग्रे स्थिताम् लङ्काम् ददर्श पवनात्मजः सरलान् कर्णिकारांश्च खर्जूरांश्च सुपुष्पितान् प्रियालान् मुचिलिन्दांश्च कुटजान् खेतकानपि प्रियङ्गून् गन्धपूर्णांश्च नीपान् सप्तच्छदांस्तथा असनान् कोविदारांश्च करवीरांश्च पुष्पितान् पुष्पभारनिबद्धांश्च तथा मुकुलितानपि पादपान् विहगाकीर्णान् पवनाधूतमस्तकान् हंसकारण्डवाकीर्णा वापि पद्मोत्पलायुताः आक्रीडान् विविधान् रम्यान् विविधांश्च जलाशयान् सन्ततान् विविधैर्वृक्षैः सर्वर्तु फलपुष्पितैः उद्यानानि च रम्याणि ददर्श कपिकुञ्जरः समासाद्य च लक्ष्मीवान् लङ्काम् रावणपालिताम् परिखाभिः सपद्माभिः सोत्पलाभिरलम् कृताम् सीतापहरणात्तेन रावणेन सुरक्षिताम् समन्ताद्विचरद्भिश्च राक्षसैः कामरूपिभिः काञ्चनेनावृताम् रम्याम् प्राकारेण महापुरीम् गृहैश्च ग्रहसंकाशैः शारदाम्बुदसन्निभैः पाण्डराभिप्रतोलीभिः उच्चाभिरभिसंवृताम् अट्टालकशताकीर्णाम् पताकाध्वजमालिनीम् तोरणैः काञ्चनैर्दीप्ताम् लतापङ्क्तिविचित्रितैः ददर्श हनुमाम् लङ्काम् दिवि देवपुरीमिव गिरिमूर्ध्नि स्थिताम् लङ्काम् पाण्डरैर्भवनैः शुभैः स ददर्श कपिः श्रीमान् पुरमाकाशगम् यथा पालिताम् राक्षसेन्द्रेण निर्मिताम् विश्वकर्मणा प्लवमानामिवाकाशे ददर्श हनुमान् पुरीम् वप्रप्राकारजघनाम् विपुलाम्बुवनाम्बराम् शतघ्नीशूलके शान्ताम् अट्टालकवतंसकाम् मनसेव कृताम् लङ्काम् निर्मिताम् विश्वकर्मणा द्वारमुत्तरमासाद्य चिन्तयामास वानरः कैलासनिलयप्रख्यम् आलिखन्तमिवाम्बरम् दीयमानमिवाकाशम् उच्छ्रितैर्भवनोत्तमैः सम्पूर्णा राक्षसैर्घोरैः नागैर्भोगवतीमिव अचिन्त्याम् सुकृताम् स्पष्टाम् कुबेराध्युषिताम् पुरा दंष्ट्रिभिर्बहुभिः शूरैः शूलपट्टिशपाणिभिः रक्षिताम् राक्षसैर्घोरैः गुहामाशीविषैरिव तस्याश्च महतीम् गुप्तिम् सागरम् च समीक्ष्य सः रावणम् च रिपुम् घोरम् चिन्तयामास वानरः आगत्यापीह हरयो
भविष्यन्ति निरर्थकाः न हि युद्धेन वै लङ्का शक्या जेतुम् सुरैरपि इमाम् तु विषमाम् दुर्गाम् लङ्काम् रावणपालिताम् प्राप्यापि स महाबाहुः किम् करिष्यति राघवः अवकाशो न सान्त्वस्य राक्षसेष्वभिगम्यते न दानस्य न भेदस्य नैव युद्धस्य दृश्यते चतुर्नामेव हि गतिः वानराणाम् महात्मनाम् वालिपुत्रस्य नीलस्य मम राज्ञस्य धीमतः यावज्जानामि वैदेहीम् यदि जीवति वा न वा तत्रैव चिन्तयिष्यामि दृष्ट्वा ताम् जनकात्मजाम् ततः स चिन्तयामास मुहूर्तम् कपिकुञ्जरः गिरिशृङ्गे स्थितस्तस्मिन् रामस्याभ्युदये रतः अनेन रूपेण मया न शक्या रक्षसाम् पुरी प्रवेष्टुम् राक्षसैर्गुप्ता क्रूरैर्बलसमन्वितैः उग्रोजसो महावीर्या बलवन्तश्च राक्षसाः वञ्चनीया मया सर्वे जानकीम् परिमार्गता लक्ष्यालक्ष्येण रूपेण रात्रौ लङ्कापुरी मया प्रवेष्टुम् प्राप्तकालो मे कृत्यम् साधयितुम् महत् ताम् पुरीम् तादृशीम् दृष्ट्वा दुराधर्षाम् सुरासुरैः हनूमांश्चिन्तयामास विनिश्वस्य मुहुर्मुहुः केनोपायेन पश्येयम् मैथिलीम् जनकात्मजाम् अदृष्टो राक्षसेन्द्रेण रावणेन दुरात्मना न विनश्येत् कथम् कार्यम् रामस्य विदितात्मनः एकामेकश्च पश्येयम् रहिते जनकात्मजाम् भूताश्चार्था विपद्यन्ते देशकालविरोधिताः विक्लवम् दूतमासाद्य तमः सूर्योदये यथा अर्थानर्थान्तरे बुद्धिः निश्चितापि न शोभते घातयन्ति हि कार्याणि दूता पण्डितमानिनः न विनश्येत् कथम् कार्यम् वैक्लव्यम् न कथम् भवेत् लङ्घनम् च समुद्रस्य कथम् नु न भवेद् वृथा मयि दृष्टे तु रक्षोभिः रामस्य विदितात्मनः भवेत् व्यर्थमिदम् कार्यम् रावणानर्थमिच्छतः न हि शक्यम् क्वचित् स्थातुम् अविज्ञातेन राक्षसैः अपि राक्षसरूपेण किमुतान्येन केनचित् वायुरप्यत्र नाज्ञातः चरेदिति मतिर्मम न ह्यस्त्य विदितम् किञ्चित् राक्षसानाम् बलीयसाम् इहाहम् यदि तिष्ठामि स्वेन रूपेण संवृतः विनाशमुपयास्यामि भर्तुरर्थस्य हीयते तदहम् स्वेन रूपेण रजन्याम् ह्रस्वताम् गतः लङ्कामभिगमिष्यामि राघवस्यार्थसिद्धये रावणस्य पुरीम् रात्रौ प्रविश्य सुदुरासदाम् विचिन्वन् भवनम् सर्वम् द्रक्ष्यामि जनकात्मजाम् इति संचिन्त्य हनुमान् सूर्यस्यास्तमयम् कपिः आचकाङ्क्षे तदा वीरो वैदेह्यादर्शनोत्सुकः सूर्ये चास्तम् गते रात्रौ देहम् संक्षिप्य मारुतिः पृषदंशकमात्रः सन् बभूवाद्भुतदर्शनः प्रदोषकाले हनुमान् तूर्णमुत्प्लुत्य वीर्यवान् प्रविवेश पुरीम् रम्याम् सुविभक्तमहापथाम् प्रासादमालावितताम् स्तम्भैः काञ्चनराजतैः शातकुम्भमयैर्जालैः गन्धर्वनगरोपमाम् सप्तभौमाष्टभौमैश्च सददर्श महापुरीम् तलैः स्फाटिकसङ्कीर्णैः कार्तस्वरविभूषितैः वैदूर्यमणिचित्रैश्च मुक्ताजालविराजितैः तलैः शुशुभिरेतानि भवनान्यत्र रक्षसाम् काञ्चनानि विचित्राणि
तोरणानि च रक्षसाम् लङ्कामुद्योतयामासुः सर्वतः समलम् कृताम् अचिन्त्यामद्भुताकाराम् दृष्ट्वा लङ्काम् महाकपिः आसीद्विषण्णो हृष्टश्च वैदेह्या दर्शनोत्सुकः स पाण्डरोद्विग्धविमानमालिनीम् महार्हजाम्बूनदजालतोरणाम् यशस्विनीम् रावणबाहुपालिताम् क्षपाचरैर्भीमबलैः समावृताम् चन्द्रोऽपि साचिव्यमिवास्य पूर्वंस्तारागणैर्मध्यगतो विराजन् ज्योत्स्नावितानेन वितत्य लोकम् उत्तिष्ठतेनैकसहस्ररश्मिभिः शङ्खप्रभम् क्षीरमृणालवर्णमुद्गच्छमानम् व्यवभासमानम् ददर्श चन्द्रम् स कपिप्रवीरः ओप्लूयमानम् सरसीवहंसम्। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये चतुर्विंशतिसहस्रिकायाम् संहितायाम् सुन्दरकाण्डे निशागमप्रतीक्षा नाम द्वितीयः सर्गः।